કોઈને પણ શત્રુ સમજવાની બુદ્ધિનો નાશ કરે છે માટે હું તને નમન કરું છું દીપ જ્યોતિ દીપ જ્યોતિર્જનાર્દન દીપો હર તું મેં પાપમ દીપ જ્યોતિર્તુ તે દીવાની જ્યોત પરબ્રહ્મ છે દીપજ્યોતિ જગતમાં માં દુખ હરનાર દેવ છે દીવો મારા પાપ દૂર કરો હે દીપ જ્યોતિ તમને મારા નમસ્કાર હો હનુમાન ચાલીસા શ્રી ગુરુ ચરણ સરો જ રજ નિજ સુધારી બર રઘુ બર વિમલ જશો जुदा कफलचारी बुद्धिहीनतनुजाने जानिके पवन कुमार बलबुद्धि विद्या देह मोहि जय हनुमान ज्ञान सागर जय कपि सति लोकौ जगर रामदूतयतुलित बलधमा अञ्जनि पुत्र पवन सुतनामा महावी रव्रम बजरङ्गी कुमतिनिवा सुमति के सङ्गी काञ्चन वरन विराज सुभेशा कानन कुण्डलकुञ्चितकेशां हाथ वज्र उर्ध्वजा विराजे कान्ते मुञ्जने उषाजे शङ्कर सुवन केशरि नन्दन प्रताप महाजगवन्दन विद्यावान् गुणि अति चातुरे रामकाज करिबेको आतुर प्रभु चरित्र शुन को राम लखन मन बसिया <coughs> सूक्ष्मरूपदरी सिंहहि दिखावा विकटरूप लंका जलावा भीमरूपदरि राम चंद्र के काज सवारे लायस जीवन लखन रघुवीर आय श्रीरघुवीरहरसिर लय रघुपति केन्हि बहुत बड़ाई तुम मम प्रिय भरत हि समवायि सहस्रवदन जस गावे अस कहि श्रीपति कण्ठल गावे सनकादिक ब्रह्मादि सा सारद सहित अहिसा जम गिगपाल जहाते कवि कोविद कहि सके कहाते तुम उपकार सुग्रीवहि केन् राम मिलाय राजपद दिन्हा विभीषण जग मन्त्रविभीषण मान लङ्केश्वर वैशव जगजान युगसहस्रजोजनपर भु लील्यो ताहि फल जानु प्रभुमुद्रिका मिलिमुखमाहि जल दादि गये अचर जनाहि दुर्गम जगत के जेते सुगम अनुग्रह तुमहरे ते ते राम दुवारे तुमर कवारे हो तनया ज्ञा बिनु पे सब सुख लहे तुम्हारे चरणा तुम रक्षक को डरना तेज संहारो या पेति नो लोकः कते काप्य भूत पिशाच निकट नहिया वे महावीर जब नाम सुनावे। रोगहरे हरे पीरा जपत निरन्तर हनुमन्त संकट ते हनुमान चुडावे मन क्रम क्रमवचन ध्यान झोलावे सब पर राम तपस्वी राजा न के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारो जुग परताप तुम्हारा हे परसेद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे। अष्टशि दिनौनिदिके दाता सबरदीन जानकी तुम हरे पासा सदा रहो के दासा ुमर भजन राम को पावे जनम जनम के दुख रघुबर पुर जाये जहाँ जन्म हरि भक्त कहाई, और देवता चित्त तन दरई हनुमंत से सर्व सुख कर संकट कटे मिटे सब पीरा जो सुमिरे हनुमंत बल बीरा जय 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 हनुमान गोसाई कृपा करहु गुरुदेव की नाई जो बार पाठ गरुटही बन्दी मह सुख यह पढ़े हनुमान चालीसा हो सि दि गौरी सासी दास सदा चेरा जेनाथ हृदय महडेरा पवनतनयसङ्कटहरण मङ्गलमूरतिरूप रामलखन सीता सहित हृदय वसहु सुरभु शियावररामचन्द्र की जय पवनसुत हनुमानकी जय उमापति महादेव की जय श्री श्रीकृष्णाष्टकं भजे व्रजे कमंडनम समस्त पाप खंडनम स्वभक्त स्वभक्तचित् तरञ्जनं सदेवनन्दनन्दनं सुपे च गोचमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् मनोजगर्वमोचनं विशालोलोचनम् विदूतगोपशोचनं नमामि पद्मलोचनं करविन्दबोधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणं कदम्बसुण्डकुण्डलं सुचारुगण्डमण्डलम् प्रजागनेकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया स नन्दया युतं सुकेकदायकं नमामि गोपनायकम् स देव पादपङ्कजं मदीयमानसे निजम् मुक्तमालकं नमामि नन्दबालकम् समस्त दोष शोषणं समस्त समस्तलोकपोषणं समस्त भुवो भरावतारकं भवाब्दिकर्णधारकं किशोरकं नमामि चित्तचोरकं दगन्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं, नवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपाकरं कृपापरं सुरद्विषनिकन्दनं नमामि गोपनन्दनं नवीनगोपनागरं नवीनकेलिलं पटं नमामि मेघसुन्दरं तडिप्रबालषट्पटम् समस्ते गोपनन्दनं हदम्बुजेकमोदनं नमामि कुञ्जमध्यगं प्रसन्नभानुशोभनं निकामकामदायकं दगन्तचारुसायकं कृसलवेणुगायकं नमामि कुञ्जनायकम् विदग्धगोपिकामनो मनोज्ञतल्पशायिनं नमामि कुञ्जकानने प्रवृद्धवहनिपायिनं यदा तदायथा तथा तथैव कृष्णसत्कथ मया सदैव गीयतां तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयं जपात्यदित्ययः पुमान् भवे नन्दनन्दने भवे भवे सुभक्तिमान् भवे भवे सुभक्तिमान् इति श्रीमद् शङ्कराचार्यविरचितं श्रीकृष्णाष्टकं सम्पूर्णम्